ॐ नमो वेङ्कटेशाय अन्दरिके नमस्कारं ईरोजि वीडियो कवच ॐ नमस्तस्मै गणेशाय सर्वविघ्नविनाशिने कार्यारम्भेषु सर्वेषु पूज्यते यः सुरैरपि श्रीमन्महागणपतेः कवचस्य ऋषिः शिवः गणपतिर्देवता च गायत्री चन्दह्येव च धर्मार्धकाममोक्षेषु विनियोगः प्रकीर्तितः स्वाहा ग्लैं बीजं विनियोगस्य कीर्तितः अथन्यासः ॐ ह्रीं क्लीं अङ्गुष्टाभ्यां नमः ग्लौं गं गणपतये तज्जनीभ्यां नमः वरवरदमध्यमाभ्यां नमः सर्वजनं मे अनामिकाभ्यां नमः वशमानयकनिष्ठिकाभ्यां नमः स्वाहा करतलकरपृष्ठाभ्यां नमः एवम् हृदयादिन्यासः ध्यानम् हस्तीन्द्राननमिन्दुचूडमरुणच्छायम् त्रिनेत्रम् रसादाश्लिष्टम् प्रिययाय सपद्मकरय स्वाङ्कस्तया सन्ततम् बीजापूरगदाधनुस्त्रिशिखयुक् चक्राब्जपाशोत्पल व्रीह्यग्रस्वविषाणरत्नकलशान्हस्तैर्वहं तं भजे कवचम् ॐ ब्रह्मबीजं शिरः पातु केवलं मुक्तिदायकं श्रीं बीजमक्षिणी पातु सर्वसिद्धिसमर्पकं हृल्लेखाश्रोत्रयोः पातु सर्वशत्रुविनाशिनी कामबीजं कपोलौ का च सर्वदुष्टनिवारणं ग्लौं गं च गणपतये वाचं पातु विनायकः वरबीजं तथा जिह्वां वरदं हस्तयोस्तदा सर्वजनं मे च बाहुद्वयं कण्ठं गणेश्वरः वशं मे पातु हृदयं पातु सिद्धीश्वरस्तदा नाभिम् आनय मे पातु सर्वसिद्धिविनायकः जङ्घयोर्गुल्फयोः स्वाहा सर्वाङ्गं विघ्ननायकः गणपतिस्त्वग्रतः पातु गणेशः पृष्टतस्तदा दक्षिणे सिद्धिदः पातु वामे मे विश्वातिहारकः दुर्जयो रक्षतु प्राच्यामाग्नेयां गणपस्तथा दक्षिणस्यां गिरिजजो नैऋत्यां शम्भुनन्दनः प्रतीच्यां स्ताणुजः पातु वायव्यामाखुवाहनः कौबेर्यामीश्वरः पातु ईशान्यामीश्वरात्मजः अथो गणपतिः पातु ऊर्ध्वम् पातु विनायकः एताभ्यो दशदिग्भ्यस्तु पातु नित्यं गणेश्वरः इतीदं कथितं देवि ब्रह्मविद्याकलेवरम् త్రైలోక్యమోహనం కవచం బ్రహ్మ రూపకం ఇది శ్రీ మహాగణపతి త్రైలోక్యమోహన కవచం సంపూర్ణం ఓం శ్రీ ప్లీజ్ సబ్స్క్రైబ్ ప్లీజ్ లైక్ షేర్ కామెంట్ మరిన్ని శ్లోకాలతో నెక్స్ట్ వీడియోలో కలుద్దాం ధన్యవాదములు